दशकम् 85 ततो मगधभूभृता चिरनिरोधसंक्लेशितं शताष्टकयुतायुतद्वितीयमीश भूमिभृताम् अनाथशरणाय ते कमपि पूरुषं प्राहिणोद अयाचत समागधक्षपणमेव किं भूयसा इयासुरभिमागधं तदनु नारदोदीरिताद युधिष्ठिरमकोद्यमात् उभयकार्यपर्याकुलः विरुद्धजयिनोध्वरात् उभयसिद्धिरित्युद्धवेशशंसुषे निजै समं पुरमीयेत युधिष्ठिरीम् अशेषदयितायुते त्वयि समागते धर्मजो विजित्य सहजैर्महिं भवदपाङ्गसंवर्धितैः श्रियं निरुपमां वहन् अहभक्तदासायितं भवन्तमयिमागधे प्रहितवान् स भीमार्जुनम् गिरिव्रजपुरं गतास्तदनु देवयूयं त्रयो यया च समरोत्सवं द्विजमिषेण तम् आगधम् अपूर्णसुकृतं त्वमुं पवनजेन सङ्क्रामयन् निरीक्ष्य सखजिष्णुना त्वमपि राजयुध्वा स्थितः अशान्तसमरोद्धतं विटपपाटनासंज्ञया निपात्य जरसस्सुतं पवनजेन निष्पाटितं विमुच्य नृपतीन् मुदा समनुगृह्य भक्तिं परां दिदेशितगतस्पृहानपि च धर्मगुप्तैः भुवः प्रचकृषि युधिष्ठिरे तदनु राजसूयाध्वरं प्रसन्नभृतिकी भवत् सकलराजकव्याकुलं त्वमप्ययि जगत्पते द्विजपदावने जाधिकं चकर्त किमु कथ्यते नृपवरस्य भाग्योन्नतिः ततः सवनकर्मणि प्रवरमग्र्य पूजाविधिं विचार्य सह देववागनुगतः स धर्मात्मजः व्यदत्त भवते मुदा सदसि विश्वभूतात्मने तदा ससुरमानुषं भुवनमेव तृप्तिं दधौ ततः सपदि चेतिपो मुनिनृपेषु तिष्ठत्स्वहो सभाजयति को जडः पशुपदुर्धुरूढं वटुम् इति त्वय स दुर्वचो विततिमुद्दमन्नासनाद् उदापतदुदायुधः समपतन्नमुं पाण्डवाः निवार्य निजपक्षगानभिमुखस्य विद्वेषिणः त्वमेव जगृषे शिरोधनुजधारिणा स्वारिणा जनुस्त्रितया लब्धया सततचिन्तया शुद्धधीः त्वया स परमेकताम् अधृतयोगिनां दुर्लभाम् ततः सुमहिते त्वया क्रतुवरे निरूढे जनो ययो जयति धर्मजो जयति कृष्ण इत्यालपन् कलः स तु सुयोधनो धृतमनासपत्नश्रिया मयार्पितसभामुखे स्थलजलभ्रमादभ्रमीत तदा हसितमुत्थितं द्रुपदनन्दना भीमयोः अपाङ्गकलया विभो किमपि तावदुज्जृम्भयन् धराभरनिराकृतो सपदि नाम बीजं वपन् जनार्दनमरुत्पुरी निलयपाये मामामयात् सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।